धीशो गुणाधीशो विद्यानिधिर्विनायकः कार्यारंभे सदा तस्मै गणेशाय नमो नमः। अष्टांगहृदयं सूत्रस्थानं प्रथमोऽध्यायः। रागादिरोगान् सततानुषक्तान् अशेषकायप्रसृतान् शेषान् औत्सुक्यमोहारतिदान् जघान यो पूर्ववैद्याय नमोऽस्तु तस्मै। अथात आयुष्कामीयम् अध्यायं व्याख्यास्यामः। इति हस्माहु आत्रेयादयो महर्षयः। आयुः कामयमानेन धर्मार्थसुखसाधनम् आयुर्वेदोपदेशेषु विधेयः परमादरः। ब्रह्मा स्मृत्वायुषो वेदं प्रजापतिमजिग्रहत् सोऽश्विनौ तौ सहस्राक्षं सोत्रिपुत्रादिकान् मुनीन् ते अग्निवेशादिकांस्ते तु पृथक् तन्त्राणि ते निरे तेभ्योऽति विप्रकीर्णेभ्यः प्रायस्सारतरोच्चयः क्रियतेष्टाङ्गहृदयं नातिसंक्षेपविस्तरं कायबालग्रहोर्ध्वाङ्ग शल्यदंष्ट्राजरावृषान् अष्टावङ्गानि तस्याहुश्चिकित्सायेषु संश्रिता वायुः पित्तं कफश्चेति त्रयो दोषाः समासतः विकृता विकृता देहं घ्नन्ति ते वर्तयन्ति च ते व्यापिनोऽपि हृन्नाभ्यो रधो मध्योर्ध्व संश्रयाः वयोः रात्रिभुक्तानां तेऽन्तमध्यादिगाक्रमात् तैर्भवेद्विषमस्तीक्ष्णो मन्दश्चाग्निः समैः समः कोष्ठक्रूरो मृदुर्मध्यो मध्यस्याक्तैः समैरपि शुक्रार्तवस्थैर्जन्मादौ विषेणेव विषक्रिमेः तैश्च तिस्रप्रकृतयो हीनमध्योत्तमाः पृथक् समधातुः समस्तासु श्रेष्ठा निन्द्याद्विदोषजाः तत्र रूक्षो लघुशीतः खरः सूक्ष्मश्चलो निलः पित्तं सस्नेहतीक्ष्णोष्णं लघुविस्रं सरं द्रवम् स्निग्धशीतो गुरुर्मन्दः श्लक्ष्णो मृत्स्नस्थिरः कफः संसर्गः सन्निपातश्च तद्वित्रिक्षयकोपतः रसासृङ्मांसमेदोऽस्थिमज्जशुक्राणि धातवः सप्तदूष्यामलामूत्रशकृत्स्वेदादयोऽपि च वृद्धिः समानिः सर्वेषां विपरीतैर्विपर्ययः रसास्वाद्वं ललवणतिक्तो क्षणकषायकाः षड्द्रव्यमाश्रितास्ते च यथा पूर्वं बलावहाः तत्राद्या मारुतं घ्नन्ति त्रयस्तिक्तादयः कफं कषायतिक्तमधुरः पित्तमन्ये तु कुर्वते शमनं कोपनं स्वस्थहितं द्रव्यम् इति त्रिधा उष्णशीतगुणोत्कर्षात् तत्र वीर्यं द्विधा स्मृतं त्रिधा विपाको द्रव्यस्य स्वाद्वं लकटुकात्मकः गुरुमन्दहिमस्निग्धश्लक्ष्णसान्द्रमृदुस्थिराः गुणाः सूक्ष्मविशदा विंशतिः सविपर्ययाः कालार्थकर्मणां योगो हीनमिथ्यातिमात्रकः सम्यग्योगश्च विज्ञेयो रोगारोग्यैककारणं रोगस्तु दोषवैषम्यं दोषसाम्यम् अरोगता निजागन्तुविभागेन तत्र रोगाद्विधा स्मृताः तेषां कायमनोभेदाद् अधिष्ठानम् अपि द्विधा रजस्तमश्च मनसोद्भौ च दोषौ उदाहृतौ दर्शनस्पर्शनप्रश्नैः परीक्षेत च रोगिणं रोगं निदानप्राग्रूपलक्षणोपशयाप्तिभिः भूमिदेहप्रभेदेन देशमाहुरिह द्विधा जाङ्गलं वातभूयिष्ठम् अनूपन्तुकफोल्बणं साधारणं सममलं त्रिधा भूदेशमादिशेत् क्षणादिर्व्याध्यवस्था च कालो भेषजयोगकृत शोधनं शमनं चेति समासादौषधं विधा शरीरजानां दोषाणां क्रमेण परमौषधं बस्तिर्विरेको वमनं तथा तैलं घृतं मधु धीधैर्यात्मादिविज्ञानं मनो दोषौषधं परं विषग्द्रव्याण्युपस्थाता रोगी पादचतुष्टयं चिकित्सितस्य निर्दिष्टं प्रत्येकं तच्चतुर्गुणं दक्षस्तीर्थात्तशास्त्रार्थो दृष्टकर्माशुचिर्विषक् बहुकल्पं बहुगुणं सम्पन्नं योग्यमौषधम् अनुरक्तशुचिर्दक्षो बुद्धिमान् परिचारकः आढ्यो रोगीभिषग्वश्यो ज्ञापकः सत्त्ववानपि साध्यो साध्य इति व्याधिर्द्विधा तौ तु पुनर्द्विधा
सुसाध्यकृचरसाध्यश्च याप्यो यश्चानुपक्रमः सर्वौषधक्षमे देहे यूनः पुंसोजितात्मनः अमर्मगोल्पहेत्वग्ररूपरूपोऽनुपद्रवः अतुल्यदुष्यदेशर्तु प्रकृतिपादसम्पदि ग्रहेष्वनुगुणेष्वेकदोषमार्गो नवः सुखः शस्त्रादिसाधनः कृच्छ्रः सङ्करे च ततो गदः शेषत्वादायुषो याप्यपथ्याभ्यासाद्विपर्यये अनुपक्रम एव स्यासितोऽत्यन्तविपर्यये औत्सुक्यमोहारतिकृद्दृष्टरिष्टोक्षनाशनः त्यजेदार्तं भिषग्भूपैर्दुष्टं त्वेषां दिशं दिशं हीनोपकरणं व्यग्रम् अविधेयं गतायुषं चण्डं शोकातुरं भीरुं कृतघ्नं वैद्यमानिनं तन्त्रस्यास्य परञ्चातो वक्ष्यते ध्यायसङ्ग्रहः आयुष्कामदिनर्त्वीहा रोगानुत्पादनद्रवाः अन्यज्ञानान्न संरक्षा मात्रा द्रव्यरसाश्रयाः दोषादिज्ञानतद्भेदतच्चिकित्साद्युपक्रमाः शुद्ध्यादिस्नेहनस्वेदरेकास्थापननावनं धूमगण्डूषदृक्सेकतृप्तियन्त्रकशस्त्रकं शिराविधिशल्यविधिशस्त्रक्षाराग्निकर्मिकौ सूत्रस्थानमिमेध्याया त्रिंशशारीरमुच्यते गर्भावक्रान्तितद्व्यापद अङ्गमर्मविभागिकं विकृतिर्दूतजं षष्ठं निदानं सार्वलौकिकं ज्वरास्तृक्श्वासयक्ष्मादिर्मदाद्यर्शोऽतिसारिणां मूत्राघातप्रमेहाणं विदर्द्याद्युदरस्य च पाण्डुकुष्ठानिलार्तानां वाताश्रयस्य च षोडश चिकित्सितं ज्वरे रक्ते कासे श्वासे च यक्ष्मणि वमो मदात्ययैर्षसु विषिदौ द्वौ च मूत्रिते विदृधौ गुल्मजठरपाण्डुशोपविसर्विषु कुष्ठश्वित्रानिलव्याधिवाताश्रयेषु चिकित्सितं द्वाविंशतिरमेध्यायः कल्पसिद्धिरतः परं कल्पो वमेर्विरेकस्य तत्सिद्धिर्बस्ति कल्पना सिद्धिर्बस्त्यापदां षष्ठो द्रव्यकल्पोत उत्तरं बालोपचारे तद्व्याधौ तद्ग्रहे द्वौ च भूतगे उन्मादेथ स्मृतिभ्रंशे द्वौ वर्त्मसु सन्धिषु दृक्तमोलिङ्गनाशेषु त्रयो द्वौ च सर्वगे कर्णनासामुखशिरो व्रणे भङ्गे भगन्धरे ग्रन्थ्यादौ क्षुद्ररोगेषु गुह्यरोगे पृथग्द्वयं विषयभुजङ्गे कीटेषु मूषकेषु रसायने चत्वारिंशोऽनपत्यानाम् अध्यायो बीजपोषणः इत्यध्यायशतं विंशं षड्भिः स्थानेरुदीरितम् इति सूत्रस्थाने प्रथमोऽध्यायः। श्रीगजाननार्पणमस्तु।